ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं कियत् पठितमासीत् अस्माभिः। अनुस्वारसन्धि मोनुस्वारः इति सूत्रं दृष्ट्वा अनुस्वारस्य प्रथमः नियमः मोनुस्वारः मान्तस्य पदस्य अनुस्वारः भवति हलिपरे सति। तथैव द्वितीयं सूत्रम् अस्माभिः पठितं नश्चापदान्तस्य झलि अपदान्तमकारस्य अनुस्वारः भवति कदा झलिपरे सति। अयं नियमः यदा अनुस्वारः भवति तदा अनुस्वारस्य परसवर्णः भवति। तस्य कृते सूत्रं वर्तते अनुस्वारस्य ययि परसवर्ण ययि प्रत्यये परे सति ययि प्रत्याहारः परे सति अथवा प्रत्याहारस्थ कश्चन वर्णः परे सति तत्र किं भवति परसवर्णः भवति। रूपाणि दृष्टानि वा पदान्तस्य पदान्ते तु विकल्पेन भवति इति नियमः अस्माभिः अधीतः। अधुना अयं भेदः अवगतः। अधुना मकारः यः कृतः अनुस्वारः यः कृतः तस् अनुस्वारसम्बन्धीनि तत्र अपवादसूत्राणि वर्तन्ते। तेषां विषये अधुना अधीयते। सूत्रं वर्तते मोराजि समः क्वौ इति सूत्रम्। तस्य अर्थः किबन्तौ राजतौ परे समः मस्य मह एव स्यात्। किबन्तौ राजतौ परे समः मस्य मह एव स्यात् एवं सूत्रार्थः। अधुना अयं सूत्रार्थः कथम् आगतः इति कृत्वा तत्र मोनुस्वारः इत्यस्मात् सूत्रात् मह इति पदम् अनुवर्तते मस्य इति। ठीक है। अन्यत् सूत्रं तु साक्षात् मोराजि समः कौ इत्येव वर्तते। अन्यानि पदानि तत्र सर्वत्र विद्यन्ते एव मह राजि समः कौ। अत्र पश्यन्तु क्विब् इति कश्चन प्रत्ययविशेषः। सः प्रत्ययविशेषः यदि राजधातुना सह युज्यते राज इति कश्चन धातुः। पश्यन्तु मह अस्मिन् सूत्रे मह इति किं पदं मह इति प्रथमा विभक्त्यन्तं पदं। राजि इति किं पदं सप्तमी एकवचनम् अस्ति। समः इति किं षष्ठी विभक्ति एकवचनं। तथा क्वौ इति कथनेन न तत्र प्रथमे क्वे इति एकः प्रत्ययः तस्य हरौ इतिवत् रूपं भवति कौ। तद्विषये हरौ सप्तमी एकवचनं हरौ इति रूपं। तथैव अत्रापि क्वौ इति सप्तम्यन्तं पदम्। अस्तु, इदं सूत्रं किं करोति? इदं सूत्रम् अपवादं करोति। कस्य अपवादं? मोनुस्वार इति सूत्रं यद् वदति किं वदति मोनुस्वारसूत्रं? पदान्तमकारस्य हल् परे सति किं भवति? अनुस्वारः। हाँ, किन्तु इदं सूत्रं किं भवति? यद्यपि पदान्ते मकारः वर्तते मकारात् परं यदि राजसम्बन्धी राजधातु वर्तते किन्तु कीदृक् राजधातुः येन अथवा यस्य कृते क्विबन्त प्रत्यय आगच्छति येन सह क्विबन्त प्रत्ययः आगच्छति अथवा यस्मिन् क्विबन्त रूपम् अस्ति
तादृक् राजधातु यदि परिवर्तते अथवा राजसम्बन्धि किमपि रूपं परिवर्तते चेत् पूर्वं विद्यमानः यः सम् उपसर्गः तस्य मकारस्य मह एव स्यात्, तस्य अनुस्वारः न कर्तव्यः इति अर्थः। But we haven't learned the kvip pratyay yet, right? No, but topic is continuing of anuswara, right? So whenever there is a pada and if there is a makara at the end of the pada, that is going to change into anuswara. So there should be hal letter after makara. That is the condition. And even kvip pratyaya is there with rajadhatu, rakara is there, so nimitta is prapta. So whenever there is a makara at the end of pada followed by any vyanjana, it is going to change into anuswara. So that should be next should be kvibanta or not, that doesn't matter. But now this sutra is coming and telling it's fine whenever there is a makara at the end of pada, but if it is followed by a particular raja dhatu which is having a form of kvibanta pratyaya, so there you should not make anuswara. Tasya makarasya makara eva भवति इति अर्थ। पश्यामः अधुना अधुना षष्ठ्यन्तम् आसीत् समः सम्बन्धी यः मकारः सः अत्र स्वीक्रियते षष्ठीविभक्त्या समः मस्य। तस्य परे किं भवेत्? राज इति कश्चन धातु विशेषः। राजधातुः यदि क्विप् प्रत्ययः क्रियते, वस्तुतः क्विप् प्रत्ययः यदा क्रियते क्विप् प्रत्ययस्य किमपि न अवशिष्यते, सर्वापहारी लोपः तस्य भवति। पकारस्य लोपयिका इत् संज्ञा भवति। कि इत्यत्र क्वि इत्यत्र सर्वेषां वर्णानाम् इत् संज्ञा भूत्वा तस्य लोपः भवति, किमपि न अवशिष्यते, केवलं राज इति रूपम् अवशिष्यते। तर्हि क्विप् प्रत्यय किमर्थं क्रियते? यदि किमपि न अवशिष्यते तस्य अस्ति प्रयोजनं। यदा यदा क्विबन्त प्रत्ययाः कृदन्त प्रत्ययाः तद्धित प्रत्ययाः उपयुज्यन्ते तदा तदा किं भवति? तस्य राज इति पदस्य अथवा किमपि धातु इत्यादिकं स्यात् तस्य प्रातिपदिक इति संज्ञा भवति। प्रातिपदिकत्वात् तत्र प्रत्ययाः भवन्ति इति अर्थः। तद् किं सूत्रम्? निमेषम् एकम्, अहं कथं विस्मृतवान्। कृत्तद्धितसमासाश्च इति सूत्रेण तस्य प्रातिपदिक संज्ञा भवति। अस्तु, अधुना अत्र पश्यन्तु, यदि पदस्य अन्ते मकारः वर्तते, मकारात् परं निमित्तं किं स्यात्? राजधातुः स्यात्। तस्मिन् राजधातौ क्विबन्त प्रत्ययः स्यात् चेत् किं? यः मकारः गतमकारे यः अनुस्वारः प्राप्नोति सः अत्र न भवेत्, मकारस्य मकार एव भवेत् इति अर्थः। चेत् तस्य अधुना उदाहरणं पश्यामः। सम प्लस राज अथवा तस्य रूपं भवति राट् इति, प्रथमान्तरूपं भवति राट्। राज इत्यत्र क्विप् प्रत्यय यदि क्रियते चेत् तत्र राट् इति रूपं भवति। अस्तु, सम इति उपसर्गः, राट् इति अग्रिमं रूपं वर्तते, शब्दरूपं वर्तते। अधुना किं? सम वस्तुतः यः उपसर्ग तस्य अपि पदसंज्ञा भवति। अयं पदान्त वर्तते, अस्य किं प्राप्तम्? अनुस्वारः प्राप्तः अस्ति। अनुस्वार प्राप्ते सति इदं सूत्रम् आयाति। इदं सूत्रं किं वदति? यदि तत्र पदं वर्तते, पदस्य अन्ते मकारः वर्तते, कीदृशः मकारः? सम संबंधी, नाम सम इति उपसर्ग निमित्तक यः मकारः वर्तते, अयं सम उपसर्ग। तस्मात् परे यदि क्विबन्तौ राजतौ वर्तते, राजसंबंधी अथवा क्विप् संबंधी राजधातु वर्तते, तस्य रूपं यदि वर्तते चेत् तत्र मकारस्य, अयं मकारः यत् तस्य मकार एव भवेत्
तत्र किमपि परिवर्तनं न भवेत् इति अर्थः। वेरी सिंपल, it is not going to change into anuswara, that's it. Makara will stay as it is. अस्तु, एकमेव उदाहरणमत्र सम्राट् इत्यस्य चक्रवर्ती इति अर्थः। अयं शब्दः वस्तुतः राज इति वर्तते, क्विबन्त प्रत्ययः भवति। राज इत्यत्र तत्र नियमाः भवन्ति, तेन सम्राट्, सम्राजौ, सम्राजः एवं तस्य रूपाणि भवन्ति। तत्र एकवचनमस्ति राट् इति, सम उपसर्गपूर्वक राट्, सम्राट्, चक्रवर्ती इति तस्य अर्थः। अयं क्विप् प्रत्यय वस्तुतः क्वौ इति कथम् आगतं? वस्तुतः क्विप् प्रत्यय तस्य पकारस्य संज्ञा भवति, क्वि इति रूपं तैः स्वीकृतं, तस्य एव सप्तमी कृता। सः एक कृदन्त प्रत्यय विशेषः वर्तते, कृत् प्रकरणे सः आयाति। अस्तु, इदम् अवगतं, सरलम् अस्ति। राट् शब्द यत्र यत्र दृश्यते तस्मात् प्राक् यदि सम उपसर्गः अस्ति चेत् तत्र अनुस्वारः न कर्तव्यः इति अर्थः। अस्तु, अग्रिमं सरलं वर्तते इदं सूत्रमपि, हेमपरे वा इति सूत्रम्। मपरे हकारे परे मस्य मो वा मह वा इति वक्तव्यं यदि सन्धिविच्छेदः क्रियते। सरलमस्ति, पुनः अत्र पश्यन्तु, एवम् अनुवृत्ति आगच्छति। मोनुस्वारः मो राजिसमः पौ मह। मो इति पदं मोनुस्वार इत्यस्मात् सूत्रात् अनुवर्तते, तस्य षष्ठ्यन्त फॉर्म। मह इति पदम् अधुना अत्रापि मो अत्रापि मो, मह मह इति रूपद्वयं। किं भवति? एकस्मिन् मो इत्यत्र षष्ठी विभक्ति अस्ति, मो राजिस्वम समः क्वौ इत्यत्र प्रथमा विभक्ति वर्तते। अधुना तत्र कथं निश्चयः कर्तव्यः? मोनुस्वार इत्यत्र षष्ठी वर्तते, मो राजिसमः क्वौ इत्यत्र प्रथमा। तत्र सर्वत्र एव अस्माभिः परंपरा फॉलो करणीया। परंपरायां यद्यद् उच्यते तत्तद् एव वयं तु परंपरा शरणाः। ते यद् वदन्ति तदेव वयं जानीमः। स्वतन्त्रतया किमर्थं तत्र प्रथमा उपयुक्ता, किमर्थं षष्ठी उपयुक्ता वयं न जानीमः। मोनुस्वार इत्यत्र षष्ठी इव कथं? व्याख्या न ज्ञायते। मस्य मोवा मान्तस्य पदस्य तत्र षष्ठी साक्षात् व्याख्यया उक्तमेव इति कृत्वा तत्र षष्ठी स्वीकरणीया। मो राजि समः क्वौ, तत्र किम् उक्तमासीत्? किबन्तौ राजतौ किबन्तौ किमासीत्? किबन्तौ राजतौ परे समः मस्य मह एव स्यात्। मह इति किं पदं? प्रथमान्तं पदम्। अत्र तु प्रथमान्तम् अस्ति, मकारः एव इति कथनात् तत्र किं? प्रथमा विभक्ति एकवचनं स्वीकर्तव्यम्। अस्तु, ततः मस्य इति पदं मोनुस्वारात् अनुवर्तते। मकारादेशः इति पदं मो राजिसमः क्वौ इत्यस्मात् अनुवर्तते। ततः इदं सूत्रं साक्षात् वर्तते, हे मपरे वा। कः अर्थः? मपरे हकारे परे मस्य मो वा। सरलं वर्तते, एकवारं पश्यन्तु। पुनः मह इति प्रथमा विभक्ति एकवचनम् अत्र वर्तते, प्रथमान्तं। राजि इत्यत्र पुनः सप्तम्यन्तम् अनुवर्तते। अत्र वस्तुतः तस्य आवश्यकता नास्ति, इदं त्यजामि अहम्। अस्य नास्ति अस्मिन् सूत्रे आवश्यकता। अस्तु, अत्र किम् उच्यते? मकारस्य स्थाने मकारः एव इति सूत्रार्थः। मकारस्य अनुस्वारः न कर्तव्यः, किन्तु कदा इति चेत् तत्र निमित्तम् उच्यते, हेमपरे वा। नाम किं? यदि तत्र हकारः वर्तते, हकारमध्ये यदि मकारः विद्यते, उदाहरणम् अत्र दीयते, किन्तु अत्र एवं अवधेयं, हकारः भवेत् मकारात् परं, तस्मिन् हकारे अपरः मकारः भवेत् चेत् मपरे हकारे परे मपरक् यदि हकारः वर्तते, मपरः विद्यते यस्मिन् हकारे, तादृक् मपरक् हकारः
किंचित दिस इज ग्रामेटिकल लैंग्वेज। हाँ, म परक हकार मतलब क्या? म पर है जिसके, ऐसा हकार परे होने पर मकार के स्थान पे मकार ही हो जावे, ऐसा। ठीक है, पश्यन्तु। इदमपि सूत्रम मोनुस्वारस्य अथवा अनुस्वारस्य अपवादम इति वक्तव्यम। हाँ, अस्तु। उदाहरणं किं मलयति, किं मलयति इति रूपं। तत्र किम् इति पदान्तरूपं किं के कानि भवन्तः जानन्ति एव। किम् इत्यस्य पदसंज्ञा वर्तते सुबन्तत्वात् सुप्तिगन्तं पदम् इत्यनेन सूत्रेण। अधुना तस्य मकारस्य किं प्राप्तं? मोनुस्वारः। मान्तस्य पदस्य अनुस्वारः स्यात् कदा? हलि। अत्र तु हल् प्रत्याहारस्थ एकः वर्णः हकारः अस्ति। हकारे परे सति अस्य पदान्तमकारस्य अनुस्वारः प्राप्तः। तत्प्राप्ते सति इदं सूत्रम् आगच्छति। सूत्रकारः पाणिनिवर्यः वदन्ति हेम परे वा, यदि परे हकारः वर्तते, हकारमध्ये यदि मकारः उपलभ्यते चेत् तत्र विकल्पेन मकारस्य मकार एव कर्तव्यः। यस्मिन् पक्षे मकारः भवति तत्र एवमेव रूपं भवति। किं हलयति, तत्र अनुस्वारस्य आवश्यकता नास्ति एकस्मिन् पक्षे, तत्र मकारः मकार एव स्थास्यते अथवा भवति। अस्तु, यदा तत्र मकारस्य मकारादेशः न कुर्मः, अपरस्मिन् पक्षे किं भविष्यति? मोनुस्वारः इति सूत्रेण अनुस्वारः भविष्यति। सरलं वर्तते। इदं तु सरलं। मलयति इत्यस्य कः अर्थः? चालयति। किं चालयति भवान् इति वक्तुं शक्यते। किं मलयति इति, इदं स्पष्टं सरलं सूत्रमस्ति। इमानि सर्वाणि अपि सूत्राणि मकारस्य अनुस्वारस्य अपवादं कुर्वन्ति। अस्तु, अग्रिमं सूत्रं यवले परे यवला वा इति। वार्तिकं वर्तते यवलपरे इति वक्तव्यं। तत् किञ्चित् यवलपरे यवला वा, अस्य कः अर्थः? वार्तिककाराः किञ्चित् ऐड् कुर्वन्ति। पाणिनिवर्येण अथवा पाणिनिवर्यैः किम् उक्तमासीत्? हे मपरे वा इति उक्तम्। हकारः स्यात्, हकारात् परं किं स्यात्? मकारः स्यात् इति उक्तम्। अधुना एते वदन्ति, वार्तिककाराः वदन्ति, ते वदन्ति केवलं मकार इति न वक्तव्यं, तत्र य व ल इति अपि ऐड् कुर्वन्तु। तेन सूत्रं कथं भविष्यति? हे म यवल परे म यवला वा इति सर्वं सम्पूर्णं सूत्रं भविष्यति। अस्तु, प्रथमतया वार्तिकम् अवगच्छन्तु, तेन स्पष्टं भविष्यति। अत्रापि हेमपरे वा इति स्थापनीयमासीत्, एतत् त्यजामः, एतत् आनयामः अग्रे। अत्रैव वार्तिकं पठ्यते यवलपरे। अस्तु, अवगच्छन्तु। तत्र वार्तिकं तु अत्रैव पठितमेव स्लैड् मध्ये। यवलपरे यवला वा, पश्यन्तु, अधुना अवगच्छन्तु। यकारे हकारे परे मकारस्य ञ अनुनासिकः यकारादेशः। उदाहरणं किम्? एकम् उदाहरणं। कि ह्यः, तत्र मकारः आसीत्, मकारस्य स्थाने यदि आदेशः करणीयः चेत् तत्र कीदृक् आदेशः भविष्यति? यः अनुनासिकः यकारः वर्तते सः आदेशरूपेण भवति। किन्तु कदा भवति? एकवारं सूत्रार्थं पश्यन्तु। यवलपरे हकारे, यवलः परे हकारे परे यवला वा, नाम किम्?
यदि पदस्य अन्ते मकारः वर्तते, मकारात् परं यदि हकारः वर्तते, किन्तु कीदृक् हकारः, यस्मिन् हकारे कदाचित् यकारः वर्तते, कदाचित् वकारः लकारः चेत् तस्मिन् मकारस्य स्थाने क्रमेण यदि परे हकारात् परे यदि यकारः वर्तते, यकारपरक हकारः वर्तते चेत् मकारस्य स्थाने अनुनासिक यकार आदेशः। यदि वकारपरक हकारः वर्तते चेत् मकारस्य स्थाने वकारः। यदि लकारपरक हकारः वर्तते मकारात् अनन्तरं चेत् तस्य मकारस्य स्थाने ल अनुनासिक लकारः भवति इति। प्रत्येकस्य उदाहरणम् अधुना वदामि। किं प्लस ह्यः इति रूपं वर्तते। किं प्लस ह्यः, तत्र किम् इत्यस्य पदसंज्ञा वर्तते। किं के कानि जानन्ति एव। पदसंज्ञा वर्तते वस्तुतः मोनुस्वारः इति सूत्रेण म अन्तस्य पदस्य अनुस्वारः भवति हल् परे सति। अत्र हकारः आसीत्, अस्य मकारस्य स्थाने अनुस्वारः प्राप्तः आसीत्। तत् प्राप्ते सति इदं सूत्रं वस्तुतः सूत्रे वार्तिकं पठ्यते इति कृत्वा इदं वार्तिकं किं वदति, यदि तत्र मकारात् परं हकारः वर्तते, हकारात् परं यदि यकारः अस्ति चेत् तत्र मकारस्य स्थाने किं भवति, अनुनासिकः यकारः। यवल परे यवला वा यवलाः इति प्रथमान्तं पदम् अस्तु, यकारः कृतः इति एकस्मिन् रूपं। विकल्पेन उक्तं पुनः वा इति कथनेन विकल्पेन, यस्मिन् पक्षे यकारादेशः अनुनासिक यकारादेशः नास्ति तत्र किं साक्षात् अनुस्वारः कर्तुं शक्यते मोनुस्वारः इति सूत्रेण। किं ह्यः इति। अस्तु, तथैव य व इत्यस्य उदाहरणम् अधुना यकारस्य समापितम्। अधुना वकारस्य। वपरे हकारे परे मस्य व, मकारस्य स्थाने व इति अनुनासिक आदेशः। उदाहरणं किम् उच्यते, किं वलयति। वलयति इत्यस्यापि अर्थः चालयति इत्येव। पश्यन्तु, किम् इति पदान्तमकारः वर्तते, तस्मात् हल् प्रत्यय परे सति अनुस्वारः प्राप्नोति। तत् प्राप्ते सति इदं वार्तिकम् आयाति। इदं वार्तिकम् अथवा वार्तिककाराः वदन्ति, यदि हकारात् परे वकारः वर्तते तदा तस्य मकारस्य अनुस्वारः विकल्पेन कर्तव्यः। वस्तुतः तस्य मकारस्य किं भविष्यति, अनुनासिक वकारः आदेशरूपेण तत्र आयाति। तेन रूपं किं वलयति इति रूपम्। यस्मिन् पक्षे अनुनासिक वकारः आदेशरूपेण न भवति तत्र मोनुस्वारः इति सूत्रेण अनुस्वारादेशः भवति। सरलम् एतदपि। अधुना तृतीयम् उदाहरणम्। यदि पदस्य अन्ते मकारः वर्तते, क्षम्यताम्, this is like a vaikalpik, right? वैकल्पिक। आम् आम्। Whenever there is a hakara followed by either yakara, vakara or lakara, that time you can either do anunasik wala ya vala, otherwise to make it simple just make it anuswara. That's it. Okay. Last example we'll see. यपरे हकारे नाम यदि तत्र हकारः वर्तते, हकारात् परम् अथवा हकार मध्ये यदि यकारः वर्तते चेत् प्रीवियस् यः मकारः तस्य किं कर्तव्यम्, अनुनासिक ल आदेशरूपेण कर्तव्यम्। अस्तु, तेन किम् एकम् उदाहरणं। किं ह्लादयति इति उदाहरणं। किं आह्लादयति, आह्लादयति इति। तत्रापि उदाहरणं पश्यन्तु। किम् इति पदान्त मकारः तत्र वर्तते, मकारात् परं हकारः वर्तते। वस्तुतः मोनुस्वार इत्यनेन अनुस्वारः प्राप्तः, किन्तु इदं सूत्रं तथा वार्तिकं च वदति, यदि हकारात् परे लकारः वर्तते
लकारः अस्ति चेत् तत्र मकारस्य स्थाने विकल्पेन अनुनासिकलकार आदेशः भवति, तेन किल् लादयति इति रूपं भवति। यस्मिन् पक्षे लकारादेशः नास्ति तस्मिन् पक्षे अनुस्वारः कर्तुं शक्यते, तेन किं लादयति इति रूपं भवति। लादयति इत्यस्य कः अर्थः? सुखयति। किं सुखयति इति, किं सुखयति इति प्रश्नः कर्तुं शक्यते। किं वस्तु सुखकारिकं भवति इति अर्थः, सुखकारकं भवति इति अर्थः। अस्तु, इदं स्पष्टं, सरलं वर्तते। इमानि धातुरूपाणि स्मर्तव्यानि। किं? यः, वलयति, मलयति, लादयति, इमानि स्मर्तव्यानि, तावदेव। जी, प्रश्नः आसीत् किमपि? किमपि प्रष्टव्यं? महोदय, आं, वदन्तु। सो थर्ड एग्जाम्पल, लपरे हकारे परे मस्य अनुस्वार लम भवति अथवा यपरे। It says yup. It's a typo or is it actually yup? Typo, na? Okay. Okay, thank you. Is lapare. Lapare, it should be. Got it. Thank you. Thank you, that's it. परिवर्तयामि। लकारे हकारे परे इति वक्तव्यमासीत्। लकारे हकारे परे मकारस्य अनुनासिकलकारः आदेशरूपेण भवति। अस्तु, अग्रे गच्छामः। अग्रिमं सूत्रमधुना मकारस्य पुनः आदेशविषयः अनुनासिकसम्बन्धिनः। न परे नः, सरलमेव तथैव वर्तते। न परे हकारे परे मस्य नः वा, तथैव सर्वं वर्तते। मोनुस्वार इत्यस्मात् मह इति पदम् अनुवर्तते। हेम परे वा इत्यस्मात् हकारः हे इति पदम् अनुवर्तते। वा इति अपि अनुवर्तते। अस्तु, तस्मात् अर्थः कः? इदं त्याज्यम्, अत्रापि अस्य आवश्यकता नास्ति। अस्यापि आवश्यकता नास्ति। पश्यन्तु, षष्ठ्यन्तपदं किं? मस्य। मकारस्य स्थाने आदेशाः भवन्ति। कीदृक् आदेशः भविष्यति? न इति आदेशः भवति। किन्तु कदा भवति? न परे हकारे। हकारः विद्यते, किन्तु कीदृक् हकारः? न परक् हकारः। नः यस्य परे विद्यते, हकारः वर्तते, हकारात् परं किं वर्तते? नकारः। इति चेत् तादृक् यदि स्थितिः वर्तते, पदस्य अन्ते मकारः, तस्मात् अनन्तरं यदि हकारः, हकारमध्ये यदि नकारः आगच्छति चेत् अस्य मकारस्य किं कर्तव्यं? नकारादेशः कर्तव्यः इति अर्थः। सरलम् उदाहरणेन ज्ञायते अधुना। पश्यन्तु, किं नुते इति उदाहरणं। किं नुते, तत्र किम् इत्यत्र पदसंज्ञा वर्तते। पदान्तमकारः, तस्य मोनुस्वारः इत्यनेन सूत्रेण अनुस्वारः प्राप्तः। अनुस्वारप्राप्ते सति न परे नः इति सूत्रम् आयाति। तेन सूत्रेण यदि मकारात् परे हकारः वर्तते, हकारात् परं यदि नकारः वर्तते चेत् मकारस्य नकारः कर्तव्यः। तेन किम्? अत्र मकारस्य नकारः कृतः एकस्मिन् पक्षे। किन्नुते इति एकं रूपं। यदा नकारादेशः न क्रियते तत्र विकल्पेन वा इति कथनेन विकल्पः। विकल्पेन किं? मोनुस्वारः इत्यनेन किन्नुते इति रूपं भवति। नुते नाम किम्? अपनयति। चोरी करके क्या लेके जा रहे हो आप, क्या छुपा रहे हो, ऐसा। किम् अपनयति, किं विलीय गच्छति इति। अस्तु, अत्र किमपि किञ्चित् उच्चारणविषये व्याकरणशास्त्रम् उच्चारविषये न वदति किमपि।
उच्चारणशास्त्रं तु शिक्षाशास्त्रं। कथम् उच्चारणकर्तव्यः तत्र कदाचित् संशयाः भवन्ति। परम्पराद्वयं वर्तते। एकस्यां परम्परायां गृह्णाति अकारस्य उच्चारणं पूर्वं कुर्वन्ति। एकस्यां परम्परायाम् अपरायां परम्परायाम् उच्यते गृह्णाति इति एकं, गृह्णाति नकारस्य उच्चारणं पूर्वं। वस्तुतः उभयता साधु। यदि कश्चन वदति गृह्णाति तदपि साधु, गृह्णाति तदपि साधु। तथैव नुते हकारस्य उच्चारणं पूर्वं क्रियते चेदपि साधु, नुते नकारस्य उच्चारणं पूर्वं क्रियते तदपि साधु। यदि अधिका जिज्ञासा अस्ति चेत् शिक्षाशास्त्रं पठन्तु। अस्तु, तत्र किं नुते इत्यत्र हकारपूर्वं वक्तव्यम् उत नकारः इति प्रश्नः छात्राः पृच्छन्ति। तस्य कृते शिक्षाशास्त्रं प्रमाणं। परम्पराद्वयमस्ति, उभयता साधु। अस्तु, अधुना समरी करोमि सर्वेषां यद्यत् पठितम्। अत्र वस्तुतः आदेशाः ये आसन्, आदेशप्रकरणम् अस्माभिः समाप्तम्। अग्रिमं प्रकरणं भविष्यति आगमप्रकरणं। वस्तुतः अत्र पश्यामः किं किम् अस्माभिः पठितं। जष्ट्वसन्धि प्रथमं सूत्रम् अस्माभिः पठितं झलां जशोन्ते। वस्तुतः कौमुदी लघुसिद्धान्तकौमुदी क्रमेण अस्माभिः न पठितम्। एतद् मया पूर्वमेव उक्तमासीत्। झलां जशोन्ते सर्वत्र फॉलो कर्तव्यं। ततः चर्त्वसन्धि खरी च इति सूत्रं वर्तते। ततः श्चुत्वसन्धि स्तोः शुनाष्टुः श्चुत्वसन्धि, तस्य अपवादात्मकम् एकं सूत्रं दृष्टम् अस्माभिः। शात् परस्य तवर्गस्य श्चुत्वं न स्यात् इति। ततः श्चुत्वसन्धि ष्टुनाष्टुः इति सूत्रं, तस्यापि अपवादात्मकं सूत्रद्वयम् आसीत्। न पदान्ताट्टोरणां तोहोषीः इति मया अत्र न स्थापितं, तत्र अभावः वर्तते, स्थानाभावः इति कृत्वा। अस्तु, ततः अनुनासिकसन्धिप्रकारः अधीतः। यरोनुनासिके वा इति सूत्रं। ततः परसवर्णसम्बन्धिनः इमानि सूत्राणि वर्तन्ते। तोर्लि अनुस्वारस्य ये परसवर्णः, ततः वा पदान्तस्य इति सूत्रत्रयम्। ततः पूर्वसवर्णसम्बन्धी इदं सूत्रमासीत्। उदस्थास्तम्भो पूर्वस्य। ततः झयोः इदमपि सूत्रम् अस्माभिः पठितं। लोपविधायकम् एकं सूत्रमासीत्, झरो झरि सवर्णे। ततः षष्ठोटि छत्वविधायकं सूत्रं, षष्ठोटि सच्छास्त्रम् इत्यादिकम् उदाहरणम् आसीत्। अनुस्वारस्य मोनुस्वारः, नश्चापदान्तस्य झलि। अनुस्वारस्य यै परसवर्ण, नश्चापदान्तस्य झलि। ततः वा पदान्तस्य इति एकं सूत्रं तत्र अधीतं। ततः मकारसम्बन्धिनः कानिचन सूत्राणि आसन्। मोराजिसमकौ अद्य एव पठितं। यदि पदान्ते मकारः, ततः अनन्तरं यदि राजधातुः वर्तते किन्तु कीदृक् राजधातुः, क्वौ नाम किं, क्विबन्तप्रत्ययः यस्मिन् विद्यते, तादृक् राजधातुः यदि अग्रे वर्तते, राजधातोः यदि किमपि रूपम् अग्रे वर्तते चेत् तस्य मकारस्य स्थाने मकार एव भवेत्, अनुस्वारः न कर्तव्यः। अयं तु नित्यः आदेशः। इदं सूत्रं नित्यं, मकारस्य मकार एव इति उक्तं, तत्र विकल्पेन न। किन्तु हेम परे वा न परेणः, अत्र तु वैकल्पिकं रूपद्वयं भवितुम् अर्हति। अत्र एतावता अद्य प्रकरणम्, एतत् प्रकरणं तु एतावता अस्माभिः किं किं पठितम्। एतत् जष्ट्वं, चर्त्वं, श्चुत्वं, ष्टुत्वम्, अनुनासिकः, परसवर्णः, पूर्वसवर्णः, लोपः, छत्वम्, अनुस्वारः, मकारादेशः। अधुना अग्रिमं प्रकरणं भविष्यति आगम। तत्र किं किम् आगमः कुत्र कर्तव्यः, तत् कंसेप्ट वी विल लर्न। जैसे कि कुक, इसमें ककारः अंते है, तो जहाँ जहाँ ककार कित आगम होगा वो कहाँ करना चाहिए, जिसको बताया उसके पहले रखना चाहिए या बाद में रखना चाहिए, वो वाला क्वेश्चन। दुट इत्यत्र टकारः वर्तते, टित् यदि आगमः भवति तो वो जिसको बताया गया उसके पहले रखना चाहिए या अंत में रखना चाहिए। हाँ, वो सारी प्रक्रिया हम इस प्रकरण में
पढ़ेंगे तो ये भी ज़रा नया कुछ आपको सीखने को मिलने वाला है इसमें से। ठीक है, थोड़ा सा प्रकरण बाकी है, धीरे धीरे ये भी समाप्त हो जाएगा। ठीक है, ओके। अत्र वयं शान्तिमन्त्रेण समापयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। हरि ओम श्री गुरुभ्यो नमः। यदि प्रश्नाः सन्ति चेत् पृच्छन्तु, अन्यथा वयं पुनः जॉइन कुर्मः। आदेशचा अर्थ म्हणजे नियम असा घ्यायचा का? म्हणजे तुम्ही न न सूत्राच्या आदेश वेळी अहं वदामि, एतस्मिन् विषये वदामि। आदेशः तथा आगमः उभयोः किञ्चित् भेदः वर्तते। आदेशः कथं कार्यं करोति? आदेशः शत्रुवत् भवति। नाम किं? स्थाने यत्र यत्र भवति तत्र यदि कश्चन आदेशः विधीयते, कश्चन प्रत्ययः भवेत्, जैसे कि बहुत सारे आदेश, मतलब क्या? किसी प्रत्यय का विधान करना किसी के स्थान पे, तो वो आदेश जो जो रहेंगे ना, वो अपने स्थानीय को हटा देंगे, जहाँ हो रहे हैं ना उसको हटा देंगे और वहाँ जाकर के बैठेंगे। जैसे कि दो राजा हैं, दोनों में फाइट हो रही है, तो जो जीतता है वो क्या करता है? दूसरे का क्या बोलते हैं उसको, सिंहासन, उसमें जाकर के बैठता है, उस राजा को हटा देता है। वैसे ही आदेश शत्रु की तरह होते हैं, और आगम जो रहेंगे ना वो मित्र की तरह रहते हैं। वो क्या करेंगे? अपने दूसरे दोस्त को भी जगा देंगे। अभी वहाँ प्रश्न आएगा, जगा देनी है इस तरफ देनी है या इस तरफ देनी है, इसके ऊपर थोड़ा डिस्कशन रहने वाला है। बीच में ही बैठाएंगे, साइड में बैठाएंगे या दूसरी साइड में बैठाएंगे, इसका डिस्कशन आगे चलने वाला है, तो वो देखेंगे, इंटरेस्टिंग है थोड़ा। ठीक है, ठीक, ये समाप्त करके हम दूसरी मीटिंग ज्वाइन करें।